श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता धिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञान गण प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्रुतिस्मृति पुराणानामालयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। सप्तमं ब्राह्मणं खलु? आमाम् आचार्य। इदम् अन्तर्यामि ब्राह्मणम् इत्युच्यते। इदानीं ब्रह्मलोकानाम् अन्तरतमं सूत्रं च वक्तव्यम् इति तदर्थम् आरम्भः। इदानीम् अत्र कथमः मन्त्रः? अथ हैनम् उद्दालकः अरुणिः पप्रच्छ याज्ञवल्क्येति होवाच मद्रे श्ववसाम पतञ्जलस्य काप्यस्य गृहेषु यज्ञमधीयानाः तस्यासीत् भार्या गन्धर्वगृहीता तमपृच्छाम कोसीति सोऽब्रवीत् कबन्ध आथर्वणः इति सोऽब्रवीत् पतञ्जलः काप्यं याज्ञिकांश्च वेत्थनत्वं काप्य तत्सूत्रं येनाहञ्च लोकः परश्च लोकः सर्वाणि च भूतानि संदृप्तानि भवन्ति इति सोऽब्रवीत् पतञ्जलः काप्यो नाहं तद्भगवन् वेदेति। स्वयं भाष्यकारः कथायाः अपि अर्थं विवृण्वन्ति इति कृत्वा वयं भाष्ये एव गच्छामः। इदानीं ब्रह्मलोकानाम् अन्तरतमं सूत्रम् अन्तरतमं सूत्रं वक्तव्यम् इति तदर्थम् आरम्भः। तच्च आगमेनैव प्रष्टव्यमिति किमस्ति? इतिहासेन आगमोपन्यासः क्रियते। पूर्वं किमस्ति? अन्तर्यामिणम् अपृच्छः इति षष्ठे ब्राह्मणे गार्गी प्रश्ने अस्ति खलु। ओताश्च प्रजापति ब्रह्मलोकेषु गार्गीति कस्मिन् खलु ब्रह्मलोकाः ओताश्च प्रोताश्चेति सोवाच गार्गी इति ब्रह्मलोकाः कस्मिन् ओतप्रोतः? अनेन तस्मिन्नपि गार्गी प्रश्ने एवमस्ति। यथैनं तदिदं सर्वम् ओतप्रोतं यस्मिन् खलु ओताश्च प्रोताश्च सर्वत्र सर्वान्तरः आत्मा अनुस्यूतः वर्तते। पंचम प्रश्न चतुर्थ प्रश्न प्रभृति य आत्मा सर्वान्तरः आत्मा वक्तव्यः इति खलु प्रक्रान्तमस्ति। सर्वेषु प्रश्नेषु तु तद् अनुवर्तते एव। तदेव स्वीकृत्य भाष्यकाराः कथम् अस्य अवतरणिकां दास्यन्ति इत्युक्तौ इदानीं ब्रह्मलोकानाम् अन्तरतमं ब्रह्मलोकाश्च ओताश्च प्रोताश्च इत्युक्तम्। इदानीं ब्रह्मलोकानाम् अन्तरतमं सूत्रं वक्तव्यम्। सूत्रं नाम ब्रह्म इति अर्थः। इदानीम् ओतप्रोतभावेन क्रमेण उच्यते। ब्रह्मलोकानामपि सूत्रभूतं किञ्चित् वस्तु वर्तते। तत् सूत्रं हिरण्यगर्भः विराट् पुरुषः इत्यादि शब्दैः उच्यते। तत् सूत्रं वक्तव्यम् इत्यदर्थम् आरम्भः। तच्च आगमेनैव प्रष्टव्यमिति हासेन उपन्यासः क्रियते। सूत्रात्मानं वक्तुम् इदं ब्राह्मणम् आरभ्यते। सूत्रात्मा
आचार्योपदेशेनैव ग्राह्यः इत्युक्तत्वात् इतिहासमुखेन आगमोपन्यासः क्रियते। अतः एवं वक्तव्यम्, एकं पदं त्रुटितमिति मन्ये, तच्च आगमेनैव प्रष्टव्यमिति इतिहासमुखेन, हासमुखेन न, इतिहासमुखेन, इतिहासमुखेन आगमोपन्यासः क्रियते। अतः एनम् उद्दालकः नामतः अरुणस्यापत्यम् आरुणिः पप्रच्छायाज्ञवल्क्येति होवाच मद्रेषु देशेषु अपसाम उचितवन्तः। इदानीं पठनेन ज्ञायते खलु अत्र विवरणस्य अपेक्षा अस्ति वा? नास्ति नास्ति। कथा उच्यते मद्दालकः, अतः एनम् उद्दालकः नामतः तस्य नाम किं वर्तते? उद्दालकः। अरुणस्य अपत्यं, पितुः नाम अरुणः, अतः अयम् आरुणिः। उद्दालकः आरुणिः पप्रच्छ किमिति, हे याज्ञवल्क्य मद्रेषु अवसाम उषितवन्तः। तस्य पतञ्जलो नाम तस्य गपिगोत्रस्य काप्यस्य गृहेषु यज्ञमधीयानाः यज्ञशास्त्राध्ययनं कुर्वाणाः। वयं यज्ञशास्त्राध्ययनं कुर्वाणाः कदाचित् मद्रेषु पतञ्जलः इति कश्चित् पुरुषः, पतञ्जलः, अयं पतञ्जलिः न, पतञ्जलस्य केचन वदन्ति पतञ्चलस्य इत्यपि पाठान्तरं वर्तते। पतञ्जलस्य कोऽपि भवतु, तत्र काकदन्तपरीक्षा न कर्तव्या। पतञ्जलस्य तस्यैव कपिगोत्रस्य काप्यस्य, पतञ्जलः एव तस्यैव कपिगोत्रः कश्चित् काप्यः अन्यः, तेषु गृहेषु कपिगोत्रः पतञ्जलः अतएव सः काप्यः, कपिगोत्रीयः इति कृत्वा एव काप्यः, अवगतं वा? काप्यः अन्यः न। पतञ्जलः सः कः? काप्यः। काप्यो नाम कपिगोत्रः इत्यर्थः। पतञ्जलस्य काप्यस्य गृहेषु यज्ञमधीयानाः यज्ञशास्त्राध्ययनं कुर्वाणाः आस्म। तस्य आसीत्, पतञ्जलस्य काप्यस्य भार्या आसीत् गन्धर्वगृहीता। गन्धर्वगृहीता इत्युक्तौ अद्यत्वे पिशाचग्रहणम् इत्यर्थः, पिशाचाविष्टा वर्तते। तमपृच्छाम तं गन्धर्वम् अपृच्छाम, तस्यां भार्यायां यः गन्धर्वः आविष्टः आसीत् तं गन्धर्वम् वयम् अपृच्छाम, किमिति? कोऽसि? सोऽब्रवीत् कबन्धो नामतः अथर्वणस्यापत्यम् आधर्वणः इति च। अहम् अथर्वणमहर्षेः अपत्यमस्मि, नामतः कबन्धोऽस्मि। सोऽब्रवीत् गन्धर्वः पतञ्जलं काप्यं याज्ञिकांश्च तच्छिष्यान्। एनं पतञ्जलं काप्यम् अवोचत्, तत्र इतरेपि शिष्याः भवन्ति खलु, तान् प्रति वेत्थत्वं भवन्तः जानन्ति वा? हे काप्य, जानीषे तत् सूत्रं? किं तत्? येन सूत्रेण अयं लोकः इदं च जन्म परश्च लोकः परञ्च प्रतिपत्तव्यं जन्म सर्वाणि भूतानि ब्रह्मादिस्तंभ पर्यन्तानि संदृब्धानि संग्रथितानि सर्गिव सूत्रेण विष्टब्धानि भवन्ति। येन तत् किं सूत्रं वेत्थ? तत् सूत्रं भवान् जानाति वा? सूत्रं नाम मङ्गलसूत्रं वा? नास्ति खलु? नास्ति, मङ्गलसूत्रं नास्ति इदम्। अत्र सूत्रं नाम सूत्रात्मा, जानाति वा? सूत्रं कीदृशमस्ति? ब्रह्मलोकपर्यन्तं गार्ग्या उक्तमस्ति। ब्रह्मलोकपर्यन्तम् ओतप्रोतभावेन वर्तते, अन्तरिक्षलोकाः पृथ्वीलोकाः अजोलोकाः अन्तरे एवम् उक्तं खलु। तस्यापि अन्तरतमः कश्चन सूत्रात्मा वर्तते। स च सूत्रात्मा कीदृशः? अयं च लोकः परश्च लोकः, अयं च लोको नाम अयं लोको नाम अस्मिन् जन्म, इदं जन्म इत्यर्थः, वर्तमानं जन्म। परश्च लोकः, परञ्च प्रतिपत्तव्यम्, अग्रे आगमिष्यति यत् जन्म तच्च सर्वाणि, तत् एवं सर्वाणि भूतानि ब्रह्मादि स्तंभ पर्यन्तानि यानि संदृब्धानि पर्यन्तानि यानि जन्तूनि वर्तन्ते, ये जन्तवः सन्ति ते यत्र तत्र संदृब्धानि, संदृब्धानि एव संग्रथितानि। मालायां किं भवन्ति? पुष्पाणि संदृब्धानि भवन्ति। तत्र तस्य मालायां पुष्पाणां सन्निवेशं किं वदन्ति? संदृब्धता इति वदन्ति। संदृब्धो नाम संग्रथितानि भवन्ति। स्रगीव सूत्रेण विष्टब्धानि भवन्ति। सूत्र
एकं सूत्रं पुष्पाणि सन्ति पुष्पमाला वर्तते पुष्पमालायाम् अन्तः सूत्रं वर्तते तस्मिन् सूत्रे इमानि पुष्पाणि सन्दृग्धानि भवन्ति खलु तद्वत् एकः सूत्रात्मा वर्तते तस्मिन् सूत्रात्मनि पुष्पवत् नानालोकाः ब्रह्मादि स्तंभपर्यन्तं पूर्वजन्म अग्रिमजन्म वर्तमानजन्म सर्वं च यस्मिन् सन्दृग्धं वर्तते तादृशं सूत्रं यस्मिन् सूत्रे इदं सर्वं सन्दृग्धं तत् सूत्रात्मानं जानासि वा प्रतिवक्तव्यं जन्म सर्वाणि च भूतानि ब्रह्मादि स्तंभपर्यन्तानि सन्दृग्धानि संग्रथितानि सर्गिव सूत्रेण विष्टब्धानि भवन्ति येन विष्टब्धानि भवन्ति तत् किं सूत्रं वेद तादृशं सूत्रं भवान् जानासि वा इति पृष्टं सोऽब्रवीत् एवं पृष्टः नाहं तद् भगवन् वेद तत् सूत्रं नाहं जाने सः कः वदतु पतञ्जलस्य काप्यस्य पतञ्जलिनां काप्य कविगोत्र पतञ्जलं काप्यं गन्धर्वः अपृच्छतु तदा पतञ्जलः काप्यः समाधानं वदति अहं न जानामि सोऽब्रवीत् एवं पृष्टः नाहं तद् भगवन् वेदेति तत् सूत्रं नाहं जाने हे भगवन् इति सम्पूजयन्नाह अदा गन्धर्वगृहे सम्पूजयन्नाह कुतः द्विवारं मन्त्रं कथं वर्तते मन्त्रे सोऽब्रवीत् कबन्धः अथर्वणः इति सोऽब्रवीत् पतञ्जलं काप्यं याज्ञिकांश्च वेत्थनुत्वं काप्य तत् सूत्रं येन अयं च लोकः परश्च लोकः सर्वाणि भूतानि सन्दृग्धानि भवन्ति इति सोऽब्रवीत् पतञ्जलः काप्यः नाहं तद् भगवन् वेदेति गन्धर्वगृहीतं स्त्रियं भगवन् इति सम्बोधनं करोति कुतः अयं यं पृच्छति पतञ्जलः काप्यः सोऽपि योग्यः अस्ति इति कृत्वा अयं यत् प्रश्नं पृच्छति तत्र स्वारस्यमस्ति इति जानाति इति कृत्वा तद् भाष्यकारः वदन्ति एवं पृष्टः हे भगवन् इति सम्पूजयन्नाह पूजयन् हे भगवन् इति सम्पूजयन्नाह किञ्चित् नाम अत्र विषयो वर्तते सम्यक् विवृणिः विवरणं कुरु विवृहि खलु विवृणिः सम्पूजयन्नाह सोऽब्रवीत् पुनः गन्धर्वः उपाध्यायम् अस्माकम् उपाध्यायान् अस्मांश्च वेत्थनुत्वं काप्यतमन्तर्यामिनमिति अन्तर्यामी इति विशेष्यते य इमं च लोकं सर्वाणि भूतानि यः अन्तरः अभ्यन्तरः यमयति नियमयति अनन्तरं प्रथमं सूत्रात्मानम् अपृच्छतु अयं झटिति वदतु अहं सूत्रात्मानं न जानामि किञ्चित् विवरणं न जानामि इत्युक्तौ भवद्वत् समाधानं न उक्तवान् न जानामि इति न उक्तवान् न जानामि इति किञ्चित् किम् उक्तवान् न जानामि मर्यादा गुरवः पृच्छन्ति चेत् किं कथं वक्तव्यमिति वदन्ति पढ़े हो आज मूड नहीं इसी गुरुजी इसलिए नहीं पढ़े ऐसा नहीं बोलना है पढ़ नहीं पाए हैं पढ़े हैं नहीं तो पढ़ने के लिए प्रयास करेंगे ऐसा बोलना है गंधर्व गृहीतं पृच्छति नाहं वेद भगवन् इति आदरेण वदति श्रुत्या इदमपि ज्ञातव्यं कथं व्यवहारः कर्तव्यः इति एवम् अपृच्छतु द्वितीयं प्रश्नं पृच्छति गन्धर्वः किमिति भवतु सूत्रात्मानं न जानाति अन्तर्यामिनं जानासि वा अन्तर्यामी कीदृशः य इमं च येत्थत्वं काप्य तमन्तर्यामिनं य इमं च लोकं परं च लोकं सर्वाणि भूतानि सन्दृग्धा य इमं च लोकं परं च लोकं सर्वाणि च भूतानि यः अन्तरो यमयति अन्तरः यमयति तादृशम् अन्तर्यामिनं त्वं वेत्थ य इमं च लोकं परं च लोकं सर्वाणि च भूतानि यः अन्तरः यमयति तम् अन्तर्यामिनं त्वं वेत्थ इति अपृच्छत् तदेव वदति तम् अन्तर्यामिनम् अन्तर्यामी विशेष्यते केन य इमं च लोकं परं च लोकं सर्वाणि भूतानि यः अन्तरः अभ्यन्तरस्थं यमयति नियमयति दारुयन्त्रमिव भ्रामयति स्वं स्वम् उचितव्यापारं कारयति इत्यर्थः दारुयन्त्रं भवति खलु दारुयन्त्रमिव भ्रामयति स्वं स्वम् उचितव्यापारं कारयति किं भ्रामयति अस्माकं पृष्ठे विषये एवं चालयति वा नाम स्वं स्वं व्यापारं कारयति
अहम् अद्य उत्तिष्ठामि, अहं तु मनुष्यः अव्यवस्थायि। सूर्यः किमर्थं 6 वादने एव आगच्छति? यथा ज्योतिषज्ञाः वदन्ति तथा करोति। किमर्थं चन्द्रः तथा करोति? चन्द्रविषये किमुक्तं? तत्रत्य विचित्रतर शातकुम्भ स्तम्भाग्र प्रत्युक्त स्फटिकशिलाशालभङ्गिकारुचिभिः रावणासुरः यदा स्नानार्थम् आगच्छति स्म, रावणासुरः शाडिष्ट अस्ति, राक्षसः। कथं चन्द्रस्य हिंसा कर्तव्या इत्युक्तौ किं करोति इत्युक्तौ मध्याह्नकाले स्नानार्थम् आगच्छति। मध्याह्नकाले ग्रीष्मकाले, तत्रापि ग्रीष्मकाले मध्याह्ने स्नानं कर्तव्यम्। तत्र शीतलजलेन खलु स्नानं कर्तव्यम्। शीतलजलं नाम ऐस् वाटर्। परन्तु तस्य चन्द्रकान्तिजलं, चन्द्रकान्तजलम् अपेक्षते। चन्द्रकान्तमणिः इति काचित् मणिः भवति, तस्मिन् मणौ कश्चिन् मणिर्भवति, तस्मिन् मणौ चन्द्रस्य किरणानि प्रसृतानि भवन्ति चेत् ततः जलं प्रस्रवति इति। परन्तु इदं प्रायः कदा सम्भवति? रात्रौ खलु सम्भवति, प्रातः सम्भवति वा? न सम्भवति। परन्तु सः प्रातः वाञ्छति। इदमेव खलु शाडिसम्। कदा वाञ्छति सः? प्रातः वाञ्छति। तदा चेत् चन्द्रकान्तिमणिसकाशात् जलस्य स्रेको न भवति, धारा न भवति चेत् चन्द्रः मृतः, चन्द्रस्य ताडनं भविष्यति। अतः यदा अयं बात्रूम्, लङ्कायां बात्रूम् प्रति गच्छति तदा चन्द्रः गत्वा सूर्यं प्रार्थयते, अरे सः स्नानार्थं गच्छति, किञ्चित् भवान् तदीय तीक्ष्णकिरणां सङ्कोचं, तीक्ष्णकिरणानां सङ्कोचं कुरु, अहं मदीयकिरणान् प्रसारयामि। तेन मदीयकिरणप्रसारेण तत्र चन्द्रकान्तमणेः उपरि मध्याह्नकाले ग्रीष्मकाले मदीयकिरणाः प्रसुप्ताः भवेयुः, तेन जलप्रस्रवणं भवति, अन्यथा सः कुप्यति। कः? रावणासुरः इति चन्द्रस्य। तद्वदत्रापि न वेत्था इति वक्तुं न शक्यते इति वदति। अस्माकं वेत्था त्वं काप्यम् अन्तर्यामिणमिति। अन्तर्यामि य इमं लोकं पराञ्च यः अभ्यन्तरः सन् यमयति, दारुयन्त्रमिव भ्रामयति, स्वं स्वम् उचितं व्यापारं कारयति। एतदर्थं स्वं स्वं उचितं व्यापारं कारयति। मया यत् कर्तव्यं तत्सर्वं अहं कदा 6 वादने उत्तिष्ठामि, किञ्चित् पाठयामि इति पतिर्भवति, गच्छामि इति पतिर्भवति। इदम् अन्तः स्थित्वा कश्चन प्रेरयति खलु। कश्चन प्रेरकं विना प्रवृत्तिर्न दृष्टा। कुतः प्रवृत्तिर्न दृष्टा इत्युक्तौ केवलस्य आत्मनः यत् स्वरूपम् अस्ति किमपि न करोति, शुद्धं खलु। कश्चन प्रेरयति इति अवश्यं स्वीकर्तव्यम्। कः प्रेरयति? पश्यतु, कः प्रेरयति इत्युक्तौ अन्यः अन्यं प्रेरयति इति स्वीक्रियमाणे कदाचित् कोपः आयाति। येनचित् कारणेन वयं सर्वे कार्यं कुर्मः, तथापि इतरप्रेरणायाम् अस्माकं तथा सौकर्यं नास्ति। स्वकीय प्रेरणायां तो अतएव आपको जब फिल्म देखने के लिए मन लग रहा है, तब कोई दिक्कत आएगा, तब दुःखं भवति वा? मनसः दुःखं भवति वा? तस्मिन्नेव काले भवन्तं प्रति पठ इत्युक्तौ दुःखं भवति। मनः अन्यत् प्रेरयति, मनः प्रेरयति इति वदामः इति वक्तुं न शक्यते। मनः अपि अन्यः प्रेरयति खलु। मनः साक्षात् चेतनपदार्थो नास्ति, स्वयम् अचेतनः। यथा शिलादिः अस्मान् प्रेरयितुं न प्रभवति, तथा मनः अपि सहकारं विना न प्रेरयितुमर्हति, जडत्वात् इति कृत्वा कश्चन चेतनः अन्तर्यामी प्रेरयति इति स्वीकर्तव्यम्। तद्विना अस्माकं नास्ति। तदेव दारुयन्त्रमिव भ्रामयति, स्वं स्वम् उचितं व्यापारं कारयति इत्यर्थः। सोऽब्रवीत् एवमुक्तः पतञ्जलः काप्यः नाहं जाने भगवन् इति सम्पूजयन्नाह। अन्तर्यामिणमपि अहं न जानामि, सूत्रात्मानमपि न जानामि,
अन्तर्यामिणमपि न जानामि। प्रश्नः गृहीतः खलु। तः सोऽब्रवीत् गन्धर्वः, पुनः गन्धर्वः सूत्र तदन्तर्गत अन्तर्यामिणोः विज्ञानं स्तूयते। इदानीं सूत्रात्मा पृष्टः अन्तर्यामी च पृष्टः। तदा सूत्रात्मज्ञानस्य अन्तर्यामिज्ञानस्य च विशेषं वदति। यः कश्चिद् वै तत् सूत्रं हे काप्य विद्याद् विजानीयात् तञ्च अन्तर्यामिनं सूत्रान्तर्गतं तस्यैव सूत्रस्य नियन्तारं विद्यात् ये इति एवमुक्तेन प्रकारेण न हि ब्रह्मविद् परमात्मविद् स हि ब्रह्मविद् परमात्मविद् सः लोकांश्च भूरादीन् अन्तर्यामिना नियम्यमानान् लोकान् वेत्ति स देवांश्च अज्ञादीन् लोकिनो जानाति वेदांश्च सर्वप्रमाणभूतान् वेत्ति भूतानि च ब्रह्मादीनि स्तोत्रेण ध्रियमानानि तदन्तर्गतेन अन्तर्यामिना नियम्यमानानि वेत्ति स आत्मानं च कर्तृभोक्तृत्व विशिष्टं तेनैव अन्तर्यामिना नियम्यमानं वेत्ति सर्वं च जगत् तथा भूतं वेत्ति एवं स्तुते सूत्रान्तर्यामि विज्ञानेन प्रवृद्धः काप्यः अभिमुखीभूतः वयञ्च इति। इदानीम् एवं प्रश्नद्वयं पृष्टं। पृष्टस्य प्रश्नद्वयस्य विषये स्तुतिमपि करोति। एतादृशस्तुतिकरणेन प्रश्नविषयीभूतः यः सूत्रात्मा प्रश्नविषयीभूतः यः अन्तर्यामी तयोः माहात्म्यं स्वयं पृष्टो अयं मया यः प्रश्नः पृष्टः तत्र तादृशप्रश्ने विषयीभूतः यः पदार्थः सः सामान्यो नास्ति इत्यभिप्रायेण किमुच्यते। यः कश्चिद् वै तत् सूत्रं हे काव्य सूत्रात्मानं यः जानाति यः अन्तर्यामिणं च जानाति अन्तर्यामी कः सूत्रात्मनः अपि अन्तर्भूतः अन्तरतमः सूत्रान्तर्गतमपि तस्य सूत्रान्तर्गतं तस्यैव सूत्रस्य नियन्तारम् अतः अन्तर्यामी इत्यनेन नियन्ता इति विवक्षितं नियन्तारं विद्यात्। एवं तत् केन प्रकारेण अस्माभिः एकः क्रमः उक्तः अग्रे एकः क्रमः वक्ष्यते। अन्तर्यामी ब्राह्मणे कश्चन क्रमः वक्ष्यते खलु पृथिवी अन्तरिक्षम् इत्यादि क्रमः उच्यते। तेन क्रमेण यः जानीयात् सः कः स एव ब्रह्मवित् परमात्मवित् सः श्रुतिः कथं वर्तते या अन्तरः सोऽब्रवीत् पतञ्जलं नाहन्तं भगवन् वेदेति सोऽब्रवीत् पतञ्जलं काप्यं याज्ञिकांश्च यो वेतत् काव्यसूत्रं विद्यात् तञ्च अन्तर्यामिणं स ब्रह्मवित् स लोकवित् स देववित् स वेदवित् स भूतवित् स आत्मवित् स सर्ववित् इति। अवगतं वा? सः यः सूत्रात्मानं जानाति यः अन्तर्यामिणं जानाति सः कः ब्रह्मवित् सः लोकवित् सः एववित् सः वेदवित् सः भूतवित् सः आत्मवित् सः आत्मवित् सर्ववित् इति सप्त वाक्यानि उक्तानि। तत्र क्रमेण अर्थः उच्यते। स वेदवित् नाम सः परमात्मानं परमात्मवित् स लोकवित् इत्यनेन लोकाः लोकशब्देन किं विवक्षितं भूरादि लोकाः विवक्षिताः। ते भूरादयः कीदृशाः लोकाः अन्तर्यामिना नियम्यमानाः लोकाः अन्तर्यामिना नियम्यमानान् लोकान् वेत्ति इति कृत्वा सः लोकवित्। अहमपि लोकविदेव अस्मि। अहं मम लोकभूरादिज्ञानानां भूः भुवः सुवः महः इति अस्ति परन्तु मम किं ज्ञानं नास्ति अन्तर्यामिना नियम्यमानतया ज्ञानं नास्ति। स देववित् अज्ञादीन् लोकिनो जानाति लोके लोकाधिष्ठातॄन् जानाति इत्यर्थः। वेदांश्च सर्वप्रमाणभूतान् वेत्ति भूतानि च ब्रह्मादीनि जानाति सूत्रेण ध्रियमाणानि तदन्तर्गतेन अन्तर्यामिना नियम्यमानानि सर्वाणि वेत्ति स आत्मविदित्यर्थते। आत्मविदिति नाम अर्थः कर्तृत्व भोक्तृत्व विशिष्टं तेनैव अन्तर्यामिना नियम्यमानं। मया उक्तं खलु अहं करोमि मयि कर्तृत्वमस्ति मया इदं कर्तव्यम् इति अन्तः कश्चित् प्रेरयति भोः तद्वशादेव मयि कर्तृत्वम् आयाति। सः अन्तर्यामी कश्चित् वर्तते तदेव वदति। कर्तृत्व भोक्तृत्व विशिष्टं तेनैव अन्तर्यामिना नियम्यमानं वेत्ति सर्वं च जगत् तथा भूतं वेत्ति। एवं स्तुते
सूत्रान्तर्यामि स्तुते सूत्रान्तर्यामि विज्ञानेन प्रलुब्धः काप्यः इदानीम् एवं वदति, प्रश्नं पृच्छति, प्रश्नं पृष्ट्वा अत्र विशेषो वर्तते इति स्वयं वदति। अयं सूत्रात्मा अयम् अन्तर्यामी च ज्ञातव्यः एव। अस्य यस्य अन्तर्यामी यस्य सूत्रात्मपरिज्ञानं यस्य अन्तर्यामी परिज्ञानं वर्तते तस्य अवश्यं सः कः? स लोकविदो, स वेदविदो, सः ब्रह्मविदो, स आत्मविद् इति स्तौति। इत्युक्तौ झटिति तस्य उत्साहो भवति। तेन प्रलुब्धः काप्यः किमवचत्? अभिमुखीभूतः। अभिमुखीभूतः अहं वयं च अभिमुखीभूतः। तेभ्यश्च अस्मभ्यः अभिमुखीभूतेभ्यः अस्मभ्यः सः किम् अब्रवीत्? गन्धर्वः सूत्रम् अन्तर्यामिणं च। तदहं सूत्रान्तर्यामि विज्ञानं वेद गन्धर्वा लब्धागमस्तन् तच्चेत् याज्ञवल्क्य। इदानीं प्रकरणं किम्? याज्ञवल्क्यस्य परीक्षा प्रकरणम्। अयं पृच्छति अहं तस्मिन् सन्दर्भे कस्य प्रश्नः अयम्? उद्दालकः अरुणिः। उद्दालकस्य वस्तुतः पतञ्जलस्य काव्यस्य गृहे अहमपि अस्मि, उद्दालकः अरुणिः वयमपि स्मः। वयं सर्वे केचन अस्माकं ग्रूप् वर्तते। सः उद्दालकः काप्यः पातञ्जलः किञ्चित् अपृच्छत्। सः अस्मान् प्रति उपदिदेश गन्धर्वः का सूत्रात्मविषये अन्तर्यामविषये अस्मान् प्रति उपदिष्टवान् इति कृत्वा अहं सूत्रात्मानम् अन्तर्यामिनं च जानामि। तादृशम् अंशं भवान् जानाति वा इति याज्ञवल्क्यं पृच्छति। अभिमुखी गन्धर्व सूत्रम् अन्तर्यामि। तदहं सूत्रान्तर्यामि विज्ञानं वेद गन्धर्वा लब्धागमस्तन् तच्चेत् याज्ञवल्क्य सूत्रं तञ्च अन्तर्यामिणम् अविद्वांश्चेत् अब्रह्मवित् सन् यदि ब्रह्मकवीः उदजहसे ब्रह्मविद्यां स्वभूताः गाः उदजसे उन्नयसि त्वम् अन्यायेन। इदानीं तत् कथायाः आरम्भः कुत्र जातः? तत्र गोलोभेन अत्र याज्ञवल्क्यः आगतः। कथं नयसि? अहं यदि ब्रह्मज्ञानं विना मम आत्मपरिज्ञानं विना जनकेन कं प्रति एते गावः उपदिष्टाः? यः मदीय प्रश्नानां समाधानं वदति, यः भवत्सु ब्रह्मविदस्ति सः नेतुं प्रभवति इति तेन कंडीशन शुड अप्लाई इति कृतमस्ति। कंडीशन किं? ब्रह्मविद् अस्ति सः जानीयात्। अहं ब्रह्मविदस्मि इति उत्थाय याज्ञवल्क्यः गाः नीतवान्। इदानीं प्रश्नः अवश्यं परीक्षा भवति, कथम् अयं ब्रह्मवित् इति पृष्टे तदा वदति, अहम् इदानीं रहस्यरूपेण अन्तर्यामिनं सूत्रात्मानं च जानामि। यदि त्वं ब्रह्मविदसि तया अवश्यम् अन्तर्यामिज्ञानमपि भवेत्, अन्तर्यामिज्ञानं च त्वत्कृते भवेत्, सूत्रात्मज्ञानं च भवेत्। यदि न भवसि, यदि तादृशं ज्ञानं नास्ति तर्हि त्वं गाः नेतुं न प्रभवसि। अब्रह्मवित्वा अब्रह्मवित् सन् यदि भवान् ब्रह्मकविः ब्रह्मज्ञानिनम् उद्दिश्य दत्ताः गावः भवान् नेतुं यदि प्रभवति, ब्रह्मकविः उदजसे मम ब्रह्मविदां स्वभूताः गावः। एताः गावः कस्य? यः ब्रह्मविद् तस्य स्वभूतः। ब्रह्मविदां स्वभूताः गाः उदजसे उन्नयसि तर्हि ततः अन्यायः एव। ततः मच्छाबदग्धस्य मूर्धा शिरस्ते तव विनष्टं पतिष्यति। अहं प्रश्नं पृष्टवान्, प्रश्नस्य समाधानं न वदसि चेत् मम शापो भवति, शापेन तव मूर्धा पतिष्यति, विनष्टं पतिष्यति। एवमुक्तो याज्ञवल्क्य आह वेद जानाम्यहं हे गौतमेति गोत्रतः तत्सूत्रं यद् गन्धर्वस्तुभ्यम् उक्तवान्, गन्धर्वस्तुभ्यम् उक्तवान् अहं तदपि जानामि। यञ्च अन्तर्यामिणं गन्धर्वाद् विविधवन्तः यूयं तञ्च अन्तर्यामिणं वेदाहमिति। एवमुक्ते प्रत्याह गौतमः यः कश्चित् प्राकृतः इदं यत् त्वया उक्तं ब्रूयात् कथं
खलु जानाति वा इति पृष्टं सः किं भवन्तम् इदानीं छात्रौ स्तः पठितं वा इत्युक्तौ भवन्तः किं वदन्ति पठितम् इत्येव न पठितम् असत्यं शुद्धं सत्यं वदन्ति वा असत्यमेव खलु वदन्ति पठितं वा इति पृच्छामि किं समाधानं भवतां मुखात् आगच्छति आम् किम् आगच्छति पठितं पठितं खलु पठितं किं पठितं तन्मा पृच्छतु उसको सवाल मत पूछे उसको पढ़े हैं फेसबुक में मैसेज वो भी पढ़ना है ना उसको कुछ पढ़े हैं तदेव वदति गौतमः यः कश्चित् प्राकृतः इदं त्वया ज्ञातं वा इत्युक्तौ ज्ञातमिति वदति तावन्मात्रेण अहं तूष्णीं भवामि वा तद्विषयः वक्तव्यः खलु यः कश्चित् प्राकृतः इदं त्वया उक्तं ब्रूयात् कथं वेद कथं ब्रूयात् वेद वेदेत्यात्मानं श्लाघयन् किं तेन गर्जितेन कार्येण दर्शय यथा वेत्थ तथा ब्रूहि वेत्थ इति पृष्टं जानासि वा इति पृष्टं जानामि इत्युक्तवान् जानामि इति कश्चन प्राकृतोऽपि वदति तथा मा ब्रूहि शब्देन मा ब्रूहि येन प्रकारेण त्वं जानासि तन् प्रकारं मह्यं ब्रूहि यं विषयं येन प्रकारेण त्वं जानासि तं विषयं तेन तच्च प्रकारं मह्यं ब्रूहि यथा वेत्थ तथा ब्रूहि सहोवाच याज्ञवल्क्यः ब्रह्मलोकाः यस्मिन् होताश्च प्रोताश्च वर्तमानकाले यथा पृथिव्यप्सु तत्सूत्रम् आगमगम्यं वक्तव्यमिति तदर्थं प्रश्नान्तरमुत्थापितमित्यतः तन्निर्णयाय आह वायुर्वै गौतम तत्सूत्रं नान्यत् सहोवाच याज्ञवल्क्यः इत्यनेन याज्ञवल्क्यस्य समाधानम् आरभ्यते किं ब्रह्मलोकाः पूर्वत्र गार्गी प्रश्ने किमासीत् ब्रह्मलोकाः यस्मिन् होताश्च प्रोताश्च वर्तमानकाले इति ब्रह्मलोकपर्यन्तम् आगतम् होतप्रोतभावे इदानीं तादृशं ब्रह्मलोकाश्च यत्र सन्ति ते वक्तव्याः पूर्वम् एवं समाधानमुच्यताम् ब्रह्मलोकाः इत्यस्य बहुवचनस्य किं प्रयोजनमुक्तं पूर्वस्मिन् अध्याये पूर्वस्मिन् ब्राह्मणे पृथ्वीलोकाः इति बहुवचनस्य एकं प्रयोजनमुक्तं खलु तत् किम् तत् पुनः चिन्तयित्वा श्वः वदतु वदन्तु प्रश्नान्तरमुत्थापितमित्यतः तन्निर्णयाय आह वायुर्वै गौतम तत्सूत्रं नान्यत् वायुरिति सूक्ष्मम् इदानीं ब्रह्मलोकाः यस्मिन् होताश्च प्रोताश्च वर्तमानकाले यथा पृथिवी अप्सु तत्सूत्रम् आगमगम्यं यथा अप्सु पृथिवी अप्सु वर्तते तथा ब्रह्मलोकाः सूत्रात्मनि वर्तते तत्सूत्रं किम् आगमगम्यं वक्तव्यमिति तदर्थं प्रश्नान्तरमुत्थापितम् इदानीं प्रश्नः गार्गी प्रश्ने ब्रह्मलोकपर्यन्तम् आगतं खलु ब्रह्मलोकाः ओताश्च प्रोताश्च इत्युक्ते कस्मिन् खलु ब्रह्म ओताश्च प्रोताश्च इति गार्ग्या पृष्टं तदा याज्ञवल्क्येन किं समाधानमुक्तं किम् अवोचत् मा पृच्छा इति निन्दितवान् अनतिप्रश्नां देवताम् अतिपृच्छसि कुतः अगमगम्यां देवताम् अनुमानगम्यां मन्यसे इति इदानीं प्रश्नः कः प्रश्नं पृष्टं खलु गार्ग्या एव पृष्टं खलु तत्रैव तस्मिन्नेव ब्राह्मणे सूत्रात्मानम् अन्तर्यामिण्यं च वक्तुं शक्यते कुतः तस्य अनयोः पृथक्करणं कृतं पुनः प्रश्नान्तरं कृत्वा तस्मिन् प्रश्ने सूत्रात्मा पूर्वस्मिन्नेव ब्राह्मणे योजयितुं शक्यते खलु ओतप्रोतभावेन क्रमेण गच्छति इति पृष्टे पूर्वं यावत् पर्यन्तम् उक्तं तत् युक्त्यापि अनुसन्धातुं शक्यते सूत्रात्मप्रभृति आगमे नैव वक्तव्यम् इत्यभिप्रायेण पृथगुपदेशः आगमगम्यं वक्तव्यमिति तदर्थं प्रश्नान्तरमुत्थापितम् इत्यतः तन्निर्णयाय आह वायुर्वै गौतम तत्सूत्रं नान्यत् वायुरिति सूक्ष्मम् आकाशवद्विष्टम्भकं पृथिव्यादीनां वायु नाम अस्माकं प्रसिद्धं न वायुर्वै वायुरिति सूक्ष्मम् आकाशवद्विष्टम्भकं पृथिव्यादीनाम् आकाशः यथा पृथिव्यादीनां विष्टम्भकं धारकम् आकाशः कः अवकाशप्रदः अतएव सः आकाशः भित्तिः वर्तते भित्तेः
भित्तिः कथं वर्तते इत्युक्तौ तत्र आकाशः अस्ति इत्येव भित्तिः वर्तते। आकाशः इति सः पदार्थः वस्तुनः स्थातुम् अवकाशं ददाति। अवकाशदम् आकाशः इत्युच्यते, तदेव तस्य आकाशः इति नाम खलु। यथा आकाशः सर्वेषां भूतानाम् अवकाशदम्, अयं सूत्रात्मा आकाशप्रभृति सर्वस्यापि अवकाशदम् इति कृत्वा आकाशस्यापि उत्कृष्टः। आकाशवद् विष्टम्भकं पृथिव्यादीनां तदात्मकं सप्तदशविध लिंगं कर्मवासनामयि प्राणिनां तत्समष्टिव्यष्ट्यात्मकं यस्य बाह्याः भेदाः सप्त मरुद्गणाः समुद्रस्येव ऊर्मयः तदेतद्वायव्यं तत्तत् सूत्रमित्यभिधीयते। अत्र स्थापयामः। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री रामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।